अनन्तो मम भूतमहेश्वरम् मोघकर्माणो मोघज्ञानाविचेतसः राक्षसी मासुरी चैव प्रकृतिमोहिनी श्रितः महात्मानसुपार्थ दैवीं प्रकृतिमाश्रितः भजन्ते मन्यमनसो ज्ञात्मा भूतिमोहम् सततं कीर्तयन्तो मां यत्यचन्त दृढवतः नमस्तेञ्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापन्ते यज्जन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विशतो मुखम् अहं कर्तूरं यज्ञ स्वाध्यायमौषधम् मममेवाब्जममग्निगिरहं हुतुं पितामहस्य जगतो माता दाता पितामहं वेदं पवित्रवोक्तं ऋकसाम्यजुरेव च साक्षी विवास शरणं सुहृता प्रभवप्रलयं सन्ततं